हरि ओम सर्वेभ्यः भागवतरसरसिकेभ्यः सुप्रभातम्। नमांसि भूयांसि देवऋषि नारदः कथं ज्ञानी अभवत् इत्यस्मिन् विषये सः स्वयमेव व्यासऋषिं ब्रवीति। किम् आख्याति च इमं स्वनिगमं ब्रह्मन् अवित्ये मदनुष्ठितम् अदान्मे ज्ञानमैश्वर्यं स्वस्मिन् भावं च केशवः स्वस्मिन् भावं च केशवः। नारद आह हे ब्रह्मन् मदनुष्ठितम् इमं स्वनिगमं स्वस्मिन् अवेत्य केशवः मे ज्ञानम् ऐश्वर्यं भावं च अदात्। अर्थात् यदा मया नारदेन भगवतः श्रीकृष्णस्य आज्ञानुसारं कर्म कृतं तदा भगवान् इमं भावं ज्ञात्वा प्रासीदत्। तदा प्रसन्नो भूयः मह्यम् आत्मज्ञानम् ऐश्वर्यं तथा च प्रेमा भक्तिं दत्तवान् इति। कथनस्य भावोऽयं यत् नारदो वक्तुमिच्छति व्यासऋषिं यदि भगवतः प्रसन्नतायै कर्माणि क्रियन्ते कृत्वा तस्मै समर्प्यन्ते चेत् सः वासुदेवः अवश्यमेव आत्मज्ञानं धनमैश्वर्यं स्वस्य च प्रेमा भक्तिं स्वभक्तेभ्यः प्रयच्छति। नास्ति संशयः। नमो नमः। धन्यवादाः।